स्थिताराधा श्रेष्ठयस्यास्ति वक्षसि वृंदावन विहारन्तं श्रीकृष्णं हृदि चिन्तये लिखामि सहजानन्द स्वामी सर्वान्निजाश्रितान् नानादेशस्थितान् शिक्षापत्रीं वृत्तालयस्थितः भ्रात्रो राम प्रतापेच्च रामयोर्धर्मजन्मनोः यावयोध्या प्रसादाख्य रघुवीराभिधौ सुतौ मुकुन्दानन्द मुख्याश्च नैष्टिका ब्रह्मचारिणः गृहस्थाश्च मया राम भट्टाध्याये मदाश्रयाः सधवा विधवायोषा याश्च मच्छिष्यतां गताः मुक्तानन्दादयो ये स्युः साधवश्चाखिलायपि स्वधर्मरक्षिका मे तैः सर्वे वाच्या सदाशिषः श्रीमन्नारायणस्मृत्या सहिताः शास्त्रसम्मताः एकाग्रेणैव मनसा पत्रीलेखः स हेतुकः अवधार्योऽयमखिलैः सर्वजीवहितावहः ये पालयन्ति मनुजाः सच्छास्त्रप्रतिपादितान् सदाचारान् सदा तेऽत्र परत्र च महासुखाः तानुलभ्यात्र वर्तन्ते ये तु स्वैरङ्कुबुद्धयः त इहामुत्र च महत्लभन्ते कष्टमेव हि अतो भवद्भिर्मच्छिष्यैः सावधानतयाखिलैः प्रीत्यै तामनुसृत्यैव वर्तितव्यम् निरन्तरम् कस्यापि प्राणिनो हिंसा नैव कार्यात्र मामकैः सूक्ष्मयूकामत्पुणादेरपि बुद्ध्या कदाचन देवतापितृयागार्थमप्यजादेश्च हिंसनम् न कर्तव्यमहिंसैव धर्म प्रोक्तोऽस्ति यन्महान् स्त्रिया धनस्य वा प्राप्त्यै साम्राज्यस्य च वा क्वचित् मनुष्यस्य दुःखस्यापि हिंसा कार्या न सर्वथा आत्मघातस्तु तीर्थेऽपि न कर्तव्यश्च न क्रुधा अयोग्याचरणात् क्वापि न विषोद्बन्धनादिना न भक्ष्यम् सर्वथा मांसम् यज्ञशिष्टमपि क्वचित् न पेयम् च सुरामद्यमपि देवनिवेदितम् अकार्याचरणे क्वापि जाते स्वस्य परस्य वा अङ्गच्छेदो न कर्तव्यः शस्त्राद्यैश्च क्रुधापि वा स्तेन कर्म न कर्तव्यम् धर्मार्थमपि केनचित् स स्वामि काष्ठपुष्पादि न ग्राह्यम् तदनग्नया व्यभिचारो न कर्तव्यः पुंभिस्त्रीभिश्चमाश्रितैः द्युतादिव्यसनम् त्याज्यम् नाद्यम् भङ्गादिमादकम् अग्राह्यानेन पक्वम् यदन्नम् तदुदकम् च न जगन्नाथपुरोऽन्यत्र ग्राह्यम् कृष्णप्रसाद्यपि मिथ्यापवादः कस्मिंश्चिदपि स्वार्थस्य सिद्धये नारोप्यो नापशब्दाश्च भाषणीया कदाचन देवतातीर्थविप्राणाम् साध्वीनाम् च सतामपि वेदानाम् च न कर्तव्या निन्दा श्रव्या न च क्वचित् देवतायै भवेद्यस्यै सुरामाम् स निवेदनम् यत्पुरो जादिहिंसा च न भक्ष्यम् तन्निवेदितम् दृष्ट्वा शिवालयादीनि देवागाराणि वर्त्मनि प्रणम्यतानि तद्देव दर्शनम् कार्यमादरात् स्ववर्णाश्रमधर्मो यः सहातव्यो न केनचित् परधर्मो न चाचर्यो न च पाखण्डकल्पितः कृष्णभक्तेः स्वधर्माद्वा पतनम् यस्य वाक्यतः स्यात्तन्मुखान्न वैश्रव्या कथावार्ताश्च वा प्रभोः स्वपरद्रोहजननम् सत्यम् भाष्यम् न कर्भिदित कृतघ्नसङ्घस्तक्तव्यो लुञ्चाग्राह्या न कस्यचित् चोरपापेव्यसनिनाम् सङ्गपाखण्डिनाम् तथा कामिनाम् च न कर्तव्यो जनवञ्चनकर्मणाम् भक्तिम् वा ज्ञानमालम्य स्त्रीद्रव्यरसलोलुभाः पापे प्रवर्तमाना स्युः कार्यस्तेषाम् न सङ्गमः कृष्णकृष्णावताराणाम् खण्डनम् यत्र युक्तिभिः कृतम् स्यात्तानि शास्त्राणि न मान्यानि कदाचन
अगालितं न पातव्यं पानीयं च पयस्तथा स्नानादिनैव कर्तव्यं सूक्ष्मजन्तुमयं भसा यदौषधं च सुरया सम्पृक्तं पललेन वा अज्ञातवृत्तवैद्येन दत्तं चाद्यं न तत्परितं स्थानेषु लोकशास्त्राभ्यां निषिद्धेषु कदाचन मलमूत्रोत्सर्जनं च न कार्यं स्थेवनं तथा तद्वारेण न निर्गम्यं प्रवेष्टव्यं न तेन स्थाने सस्वामिकेवासत्कार्यो पृष्ट्वा न तत्पतिम् ज्ञानवार्ता श्रुतिर्नार्या मुखात् कार्या न पुरुषैः न विवादस्त्रिया कार्या नरा ज्ञान च तज्जनैः अपमानो न कर्तव्यो गुरुणां च वरीयसाम् लोके प्रतिष्ठितानां च विदुषां शस्त्रधारिणां कार्यं न सहसा किञ्चित् कार्यो धर्मस्तु सत्परम् पाठनीयाधीत विद्या कार्यस्तम्बोन्वहंसताम् गुरुदेवमनुपेक्षार्थं न गम्यं रिक्तपाणिभिः विश्वासघातो न कार्यस्वश्लाघास्वमुखेन च यस्मिन् परिहिते पिष्युर्दश्यानङ्गानि चात्मनः तदुष्यं वसनं नैव परिधार्यं मदस्त्रितैः धर्मेण रहिता कृष्णभक्तिः कार्यान् सर्वथा अग्ननिन्दाभयानैव त्याज्यं श्रीकृष्णसेवनम् उत्सवाहेषु नित्यं च कृष्णमन्दिरमागतैः कुम्भिस्पृश्यान वनितास्तत्र ताभिश्च पूरुषाः कृष्णदीक्षाङ्गुरौ प्राप्ते स्थूलसीमालिके गले धार्ये नित्यं चोर्ध्वपुण्ड्रं ललाटादौ द्विजातिभिः तत्तु गोपीचन्दनेन चन्दनेनाथवा हरेः कार्यं पूजावशिष्टेन केशरादियुतेन च तन्मध्येव कर्तव्यः पुण्ड्रद्रव्येण चन्द्रकः कुङ्कुमेनाथवा वृत्तौ राधालक्ष्मीप्रसादिना सच्छुद्रा कृष्णभक्ताये तैस्तु मालोर्ध्वपुण्ड्रके द्विजातिवद्धारणीये निजधर्मेषु संस्थितैः भक्तैस्तदितरेर्माले चन्दनादीन्धनोद्भवे धार्ये कण्ठे ललाटेऽथं कार्यं केवलचन्द्रकः त्रिपुण्ड्ररुद्राक्षधृतिर्येषां स्यात् स्वकुलागता तैस्तु विप्रादिभिः क्वापि न त्याज्यासा मदाश्रितैः एकात्म्यमेव विज्ञेयं नारायणमहेशयोः उभयोर्ब्रह्मरूपेण वेदेषु प्रतिपादनात् शास्त्रोक्तापद्धर्मो यः सत्त्वल्पापदिकर्भिजित मदाश्रितैर्मुख्यतया ग्रहीतव्यो न मानवैः प्रत्यहं तु प्रबोद्धव्यं पूर्वमेवोदयद्रवेः विधाय कृष्णस्मरणं कार्यस्तौ च विधिस्ततः उपविश्यैव चैकत्र कर्तव्यं दन्तधावनम् स्नात्वा शुच्यम्बुना धोते परिधार्येत वाससि उपविश्य ततः शुद्धासने शुचिभूतले असङ्कीर्ण उपस्पृश्यं प्राङ्मुखं वत्तरामुखम् कर्तव्यमूर्ध्वपुण्ड्रं च कुम्भिरेव स चन्द्रकम् कार्यस्तधवनारीभिर्भाले कुङ्कुमचन्द्रकः पुण्ड्रं वा चन्द्रको भाले न कार्यो मृतनाथया मनसा पूजनं कार्यं ततः कृष्णस्य चाखिलैः प्रणम्य राधा कृष्णस्य लेख्यार्चान्ततयादरात् शक्त्या जपित्वा तन्मन्त्रं कर्तव्यं व्यावहारिकम् ये त्वं वरीषवद्भक्ताः शुरिहात्मनिवेदिनः तैश्च मानसपूजान्तं कार्यमुक्तक्रमेण वै शैली वा धातुजामूर्तिः शालग्रामूर्त्येव तैः द्रव्यैर्यथा तैः कृष्णस्य जप्योऽथाष्टाक्षरो मनुः स्तोत्रादेरथ कृष्णस्य पाठः कार्यस्व शक्तितः तथा न धीत गीर्वाणैः कार्यं तन्नाम कीर्तनम् हरेर्विधाय नैवेद्यं भोज्यं प्रासादिकं ततः कृष्णसेवापरैः प्रीत्या भवितव्यं च तैः सदा
प्रोक्तास्ते निर्गुणा भक्ता निर्गुणस्य हरेर्यतः सम्बन्धात्क्रिया सर्वा भवन्त्येव हि निर्गुणाः भक्तैरेतेस्तु कृष्णाया नर्पितम् वार्यपि क्वचित् नवेयम् नैव भक्ष्यम् च पत्रकन्दफलाद्यपि सर्वैरसक्तौ वार्धक्याद्वरीयस्यापदाथवा भक्ताय कृष्णमन्यस्मै दत्त्वा वृत्त्यम् यथा बलम् आचार्येणैव दत्तम् यदस्त तेन प्रतिष्ठितम् कृष्णस्वरूपम् तत्सेवम् वन्दमेवेतरत्तु यत् भगवन्मन्दिरम् सर्वैः सायम् गन्तव्यमन्वहम् नाम सङ्कीर्तनम् कार्यम् तत्रौ चैराधिकापतेः कार्यास्तस्य कथा वार्ता श्रव्याश्च परमादराद वादित्रसहितम् कार्यम् कृष्णकीर्तनमुत्सवे प्रत्यहम् कार्यमित्थम् हि सर्वैरपि मदाश्रितैः संस्कृतप्राकृतग्रन्थाभ्यासश्चापि यथा मति यादृशैर्यो गुणैर्युक्तस्ताद्रशै स तु कर्मणि योजनीया विचार्यैव नान्यथा तु कदाचन अन्नवस्त्रादिभिः सर्वैः स्वकीया परिचारकाः सम्भावनीया सततम् यथा योग्यम् यथा धनम् यद्रगुणो यः पुरुषस्ताद्रशावचनेन सह देशकालानुसारेण भाषणीयो न चान्यथा गुरुभूपालवर्षिष्ठस्यागि विद्वत्तपस्विनाम् अभ्युत्थानादिना कार्यः सन्मानो विनयन्वितैः नौरो कृत्वा पादमेकम् गुरुदेव नृपन्तिके उपवेश्यम् सभायाम् च जानू बद्ध्वा न वाससा विवादो नैव कर्तव्यः स्वाचार्येण सह क्वचित् पूज्योन्न धनवस्त्रादेर्यथा शक्ति स चाखिलैः समायान्तम् निसंन्यासु प्रत्युद्गन्तव्यमादरात् तस्मिन्यात्तनुगम्यम् च ग्रामान्तावधिमच्छ्रितैः अपि भूरि फलम् कर्म धर्मापेतम् भवेद्यदि आचर्यम् तर्हि तन्नैव धर्मः सर्वार्थदोस्तिः पूर्वैर्महद्भिरपि यद् अधर्माचरणम् क्वचित् कृतम् स्यात् तत्तु न ग्राह्यम् ग्राह्यो धर्मस्तु तत्कृतः गुह्यवार्ता तु कस्यापि प्रकाश्या नैव कुत्रचित् समदृष्ट्या न कार्यश्च यथा हार्चा व्यतिक्रमः विशेषनियमो धार्यश्चातुर्मास्येऽखिलैरपि एकस्मिन् श्रावणे मासि सत्त्वशक्तेस्तु मानवैः विष्णोः कथाया श्रवणम् वाचनम् गुणकीर्तनम् महापूजा मन्त्रजपस्तोत्रपाठ प्रदक्षिणाः साष्टाङ्गप्रणतिश्चेति नियमायुत्तमा मताः एतेष्वेकतमो भक्त्या धारणीयो विशेषतः एकादशीनाम् सर्वासाम् कर्तव्यम् व्रतमादरात् कृष्णजन्मदिनानाम् च शिवरात्रेत्सवोत्सवम् उपवासदिनेत्याज्या दिवा निद्रा प्रयत्नतः उपवासस्तयानैषेन्मैथुनेनैव यन्नृणाम् सर्ववैष्णवराजश्रीवल्लभाचार्यनन्दनः श्रीविठ्ठलेश कृतवान्यम् व्रतोत्सवनिर्णयम् कार्यास्तमनुसृत्यैव सर्व एव व्रतोत्सवाः सेवारीतिश्च कृष्णस्य ग्राह्या तदुदितैव हि कर्तव्याद्वारिका मुख्यतीर्थयात्रा यथा विधि सर्वैरपि यथाशक्तिभाव्यम् दीने सुवत्सलैः विष्णुश्रियो गणपति पार्वती च दिवाकरः एता पूज्यतया मान्या देवता पञ्चमामकैः भूतादिवद्रवे क्वापि वर्म नारायणात्मकम् जप्यम् च हनुमन्मन्त्रो जप्यो न क्षुद्रदैवतः रवेरिन्दोश्चोपरागे जायमाने परक्रियाः हित्वा सुसुतिभिः सर्वैः कार्यकृष्णमनुर्जपः जातायामथ तन्मुक्तौ कृत्वा स्नानम् स तैलकम् देयम् दानम् गृहिजनैः शक्त्यान्यैश्वर्त्यैश्वरः जन्मा शौचम् मृता शौचम् स्वसम्बन्धानुसारतः पालनीयम् यथा शास्त्रम् चातुर्वर्ण्यधनिर्मम
भाव्यम् समदमक्षान्ति सन्तोषादिगुणान्विदैः ब्राह्मणैः शौर्यधैर्यादिगुणोपेतैश्च बाहुजैः वैश्यैश्चक्षुषिवाणिजपुषीदमुखवृत्तिभिः भवितव्यम् तथा शूद्रैर्द्विजसेवादिवृत्तिभिः संस्काराश्चाह्निकम् साद्धम् यथा कालम् यथा धनम् स्वस्वगृह्यानुसारेण कर्तव्यम् च द्विजन्मभिः अज्ञानाज्ञानतो वापि गुरुवा लघुपाचकम् क्वापि स्यात्तर्हिन्तत्प्रायश्चित्तम् कार्यम् स्वशक्तितः वेदाश्च व्याससूत्राणि श्रीमद्भागवताभिधम् पुराणम् भारते तु श्रीविष्णोर्नाम सहस्रकम् तथा श्रीभगवद्गीता नीलीश्च विदुरोदिता श्रीवासुदेव माहात्म्यम् स्कान्दवैष्णवखण्डकम् धर्मशास्त्रान्तर्गता च याज्ञवल्क्यर्षे स्मृतिः एतान्यष्टममेष्टानि सच्छास्त्राणि भवन्ति हि स्वहितेच्छुभिरेतानि मत्स्यै सकलैरपि श्रोतव्यान्यथ पाठ्यानि कथनीयानि च द्विजैः तत्राचारव्यवहृति निष्कृतानाम् च निर्णये ग्राह्यामिताक्षरोपेता याज्ञवल्क्यस्य च स्मृतिः श्रीमद्भागवतस्यैषु स्कन्धो दशमपञ्चमौ सर्वाधिकतया ज्ञेयो कृष्णमाहात्म्यबुद्धये दशमः पञ्चमस्कन्धो याज्ञवल्क्यस्य च स्मृतिः भक्तिशास्त्रम् योगशास्त्रम् धर्मशास्त्रम् क्रमेण मे शारीरकाणाम् भगवद्गीतायाश्चावगम्यताम् रामानुजाचार्यकृतम् भाष्यमाध्यात्मिकम् मम एतेषु यानि वाक्यानि श्रीकृष्णस्य वृषस्य च अत्युत्कर्षपराणि स्युस्तथा भक्तिविरागयोः मन्तव्यानि प्रधानानि तन्येवेतरवाक्यतः धर्मेण सहिताकृष्णभक्तिकार्येति तद्रहः धर्मो ज्ञेयः सदाचारश्रुतिस्मृत्युपपादितः महात्म्यज्ञानयुग्भूरिस्नेहो भक्तिश्च माधवे वैराग्यम् ज्ञेयमप्रीति श्रीकृष्णेतरवस्तुषु ज्ञानम् च जीवमायेश रूपाणाम् सुष्ठु वेदनम् हृत्स्थाणुसूक्ष्मश्चिद्रूपो ज्ञाता व्याप्याखिलम् तनुम् ज्ञानशक्यास्थितो जीवो ज्ञेयच्छिद्यादिलक्षणः त्रिगुणात्मा तमकृष्णशक्तिर्देह तदीययोः जीवस्य चाहम् ममता हेतुर्मायावगम्यताम् हृदये जीववज्जीवे यन्तर्यामितयः स्थितः ज्ञेयः स्वतन्त्र ईशोऽसौ सर्वकर्मफलप्रदः स श्रीकृष्णः परम् ब्रह्म भगवान् पुरुषोत्तमः उपास्यैष्टदेवो नः सर्वाविर्भावकारणम् स राधया यतो ज्ञेयो राधाकृष्ण इति प्रभुः रुक्मिण्यारमयोपेतो लक्ष्मीनारायणः स हि ज्ञेयोऽर्जुनेन युक्तोऽसौ नरनारायणाभिधः बलभद्रादियोगेन तत्तन्नामोच्यते स च एते राधादयो भक्तास्तस्य स्युपार्श्वतः क्वचित् क्वचित्तदङ्गेति स्नेहाच्चतु ज्ञेयस्तदैकलः अतश्चास्य स्वरूपेषु भेदो ज्ञेयो न सर्वथा चतुरादिभुजत्वम् तु द्विबाहोस्तस्य चैच्छिकम् तस्यैव सर्वथा भक्तिः कर्तव्यामनुजैर्भुवि निःश्रेयसकरम् किञ्चित् ततोऽन्यन्येति दृश्यताम् गुणिनाम् गुणवत्ताया ज्ञेयम् ह्येतत्परम् फलम् कृष्णे भक्तिश्च सत्सङ्गोऽन्यथा यान्ति विदोप्यधः कृष्णस्तदवताराश्च ध्येयास्तत्प्रतिमापि च न तु जीवानुदेवाद्य भक्ता ब्रह्मविदोऽपि च निजात्मानम् ब्रह्मरूपम् देहत्रयविलक्षणम् विभाव्यतेन कर्तव्या भक्तिः कृष्णस्य सर्वदा श्रव्य श्रीमद्भागवत दशमस्कन्धयादरात् प्रत्यहम् वा सकृद्वर्षैर्वर्षैवाच्योऽथ पण्डितैः कारणीया पुरश्चर्या पुण्यस्थानेश्च शक्तितः विष्णुनामसहस्रादेश्चापि कार्यर्थितप्रदा।
देव्यामापदि कष्टायाम् मानुष्याम् वा गदादिषु यथा सपररक्षा स्यात् तथा वृत्त्यम् न तन्यथा देशकालवयोवित्तजातिशक्त्यनुसारतः आचारोऽव्यवहारश्च निःसृतम् चार्वधार्यताम् मतम् विशिष्टाद्वैतम् मे गोलोको धाम चर्चितम् तत्र ब्रह्मात्मना कृष्णसेवा मुक्तिश्च गम्यताम् एते साधारणा धर्मा पुंसाम् सर्वणाम् च सर्वतः मदाश्रितानाम् कथिता विशेषानथ कीर्तये मध्येष्ठावरदभ्रातुसुताभ्याम् तु कदाचन स्वासन्न सम्बन्धहीना नोपदेश्या हि योषितः न स्पृष्टव्यास्तता क्वापि भाषणीयास्तता न हि क्रौर्यम् कार्यम् न कस्मिंश्चिन्यासो रक्ष्यो न कस्यचित् प्रतिभूत्वम् न कस्यापि कार्यम् च व्यावहारिके भिक्षया पदतिक्रम्या न तु कार्यम् ऋणम् पतित स्वशिष्यार्पित धान्यश्च कर्तव्यो विक्रयो न च जीर्णम् दत्त्वा नवीनम् तु ग्राह्यम् तन्नेष विक्रयः भाद्रशुक्लचतुर्थ्याम् च कार्यम् विघ्नेश पूजनम् ईशकृष्णचतुर्ग्रस्याम् कार्यार्चा च हनुमतः मदाश्रितानाम् सर्वेषाम् धर्मरक्षणहेतवे गुरुत्वे स्थापिताभ्याम् च ताभ्याम् दीक्षा मुमुक्षवः यथाधिकारम् संस्थाप्य स्वे स्वे धर्मे निजाश्रिताः मान्याः सन्तश्च कर्तव्यः सच्छास्त्राभ्यासयादरात् मया प्रतिष्ठापितानाम् मन्दिरेषु महत्सु च लक्ष्मीनारायणादीनाम् सेवा कार्या यथाविधि भगवन्मन्दिरम् प्राप्तो यौन्नार्थीकोऽपि मानवः आदरात् सम्भाव्यो दानेनान्नस्य शक्तितः संस्थाप्य विप्रम् विद्वांसम् पाठशालाम् विधाप्य च प्रवर्तनीया सद्विद्या भूयत्सुकृतम् महत अथैतयोस्तु भार्याभ्यामाज्ञया पत्युरात्मनः कृष्णमन्त्रोपदेशश्च कर्तव्यस्त्रिभ्यैव हि शासन्न सम्बन्धहीना नरास्ताभ्यम् तु कर्मिदित न स्पृष्टव्या न भाष्याश्च तेभ्यो दर्शम् मुखम् न च गृहाख्याश्रमिणो येषु पुरुषा मदुपस्रताः स्वासन्न सम्बन्धहीना न स्पृश्या विधवाश्च तैः मात्रा स्वस्त्रादुहित्रा वा विजनेतु वयस्थया अनापदि न तैस्थेयम् कार्यम् दानम् न योषितः प्रसङ्गोऽव्यवहारेण यस्या केनापि भूपतेः भवेत्तस्या स्त्रिया कार्यप्रसङ्गो नैव सर्वथा अन्नाद्यै शक्तितोऽभ्यर्च अतिथिस्तैर्गुहागतः दैवम् पैत्रम् यथा शक्तिकर्तव्यम् च यथोचितम् यावज्जीवम् च शुश्रूषा कार्या मातुर्पितुर्गुरोः रोगार्तस्य मनस्यस्य यथाशक्ति च मामकैः यथाशक्त्युद्यमकार्यो निजवर्णाश्रमोदितः मुष्मच्छेदो न कर्तव्यो वृषस्य कृषिवृत्तिभिः यथाशक्ति यथा कालम् सङ्ग्रहोन्न धनश्च तैः यावद्ध्ययम् च कर्तव्यः पशुमद्भिस्तृणस्य च गवादीनाम् पशूनाम् च तृणतोयादिभिर्यदि सम्भावनम् भवेत् स्वेन रक्ष्यास्ते तर्हि नान्यथा सशाक्षमन्तरालेखम् पुत्रमित्रादिनापि च भुवित्तदानादानाभ्याम् व्यवहारम् न कर्हिदित कार्ये वैवाहिके स्वस्य नरस्य वाक्यधनस्य तु भाषाबन्धो न कर्तव्यः सशाक्षम् लेखमन्तरा आयद्रव्यानुसारेण व्ययः कार्यो हि सर्वदा अन्यथा तु महाद्दुःखम् भवेदित्यवधार्यताम् द्रव्यस्यायो भवेद्यावान् व्ययो भाव्यावहारिके तौ संस्मृत्य स्वयम् लेखो स्वक्षरे प्रतिवासरम् निजवृत्त्युद्यमप्राप्तधनधान्यादितस्तदैः अर्त्योदशांश कृष्णाय विंशांशस्तिह दुर्बलैः
एकादशी मुखानाम् च व्रतानाम् निजशक्तितः उद्यापनम् यथा शास्त्रम् कर्तव्यम् चिन्तितार्थदम् कर्तव्यम् कारणीयम् वाक् श्रावणे मासि सर्वथा बिल्वपत्रादिभिः प्रीत्या श्रीमहादेव पूजनम् स्वाचार्यान्नरुणम् ग्राह्यम् श्रीकृष्णस्य च मन्दिरात् ताभ्याम् सव्यवहारार्थम् पात्रभुंसाम् शुकादि च श्रीकृष्णगुरुसाधूनाम् दर्शनार्थम् गतौ पथि तत्स्थानेषु न जग्राह्यम् परान्नम् निजपुण्यहृत प्रतिज्ञातम् धनम् देयम् यस्यात् तत्कर्मकारिणे न गोप्यमृणशुद्ध्यादिव्यवहारम् न दुर्जनैः दुष्पालश्च रिपूणाम् वा नृपस्वपद्रवेण वा लज्जा धनप्राणनाश प्राप्तस्याद्यत्र सर्वथा मूलदेशोऽपि सस्येषाम् सव्य एव विचक्षणैः त्याज्योमराश्रितैस्थेयम् गत्वा देशान्तरम् सुखम् आढ्यैस्तु गृहिणीः कार्या अहिंसा वैष्णवामखाः तीर्थेषु पर्वसु तथा भोज्याभिप्राश्च साधवः महोत्सवा भगवतः कर्तव्या मन्दिरेषु तैः देयानि पात्रविप्रेभ्यो दानानि विविधानि च वराश्रितैर्भवेद्धर्मशास्त्रमाश्रित्य चाखिलाः प्रजा स्वा पुत्रवत्पाल्या धर्मस्थाप्यो धरातले राज्याङ्गोपाय सन्वर्गा ज्ञेयास्तीर्थानि चाध्यसा व्यवहारविदः सभ्या दण्ड्या दण्ड्याश्च लक्षणैः सभट्टकाभिर्नारीभिः सेव्य स्वपतिरीशवत अन्धो रोगी दरिद्रो वा सन्धो वाच्यम् न दुर्बलः रूपयौवनयुक्तस्य गुणिनोन्नरनस्य तु प्रसङ्गो नैव कर्तव्यस्ताभिः साहजिकोऽपि च नरेक्षणाभ्यूरुकुचा नित्तरीया च नो भवेत् साध्वी स्त्री न च भण्डेक्षा न निर्लज्जादिसङ्गिनी भूषा सदम् सुमधुतिः परगेहोपवेशनम् त्याज्यम् हास्यादि च स्त्रीभिः पत्यो देशान्तरम् गते विधवाभिस्तु योऽसाभिः सेव्यस्पतिधिया हरिः आज्ञायाम् पितृपुत्रादैर्भृत्यम् स्वातन्त्र्यतो न तु श्वासन्न सम्बन्धहीना नरास्पृश्या न कर्हिजित तरुणैस्तैश्च तारुण्यैर्भाष्यम् नावश्यकम् विना स्तनन्धयस्य नुस्पर्शेन दोषोऽस्ति पशोरिव आवश्यके च वृद्धस्य स्पर्शे तेन च भाषणे विद्यानासन्न सम्बन्धात्ताभिः पाठ्या न कापि नुः व्रतोपवासै कर्तव्यो मुहुर्देहदमस्तथा धनम् च धर्मकार्येऽपि स्वनिर्वाहोपयोगीयत देयम् ताभिर्न तक्वापि देयम् चेदधिकम् तदा कार्यश्च सकृदाहारस्ताभिः सापस्तु भूतले मैथुनाशक्तयोर्वीक्षा क्वापि कार्या न देहिनोः वेशो न धार्यस्ताभिश्च सुवासिन्या स्त्रियस्तथा न्यासिन्या वीतरागाया विकृतश्च न कर्हिजित सङ्गो न गर्भपादिन्या स्पर्शकार्यश्च योषितः शृङ्गारवर्ता नृणाम् कार्या श्रव्या न वैक्वजितम् निजसम्बन्धिभिरपि तारुण्यै तरुणै नरैः साकम् रहसि न स्थेयम् ताभिरापदमन्तरा न होलाखेलनम् कार्यम् न भूषादेश्च धारणम् न धातुसूत्रयुक्सूक्ष्मवस्त्रादेरपि कर्हिजित सधवा विधवाभिश्च न स्नातव्यम् निरम्बरम् स्वजोदर्शनम् स्त्रीभिर्गोवनीयम् न सर्वथा मनुष्यम् चांशुकादीनि नारी क्वापि रजस्वला दिनत्रयम् स्पृशन्नैव स्नात्वा तुर्यैः निशस्पृशेत् नैष्टिकव्रतवन्तो ये वर्णिनो मदुपश्रयाः तैः स्पृश्या न स्त्रियो भाष्या न च वीक्षाश्च ताधिया तासाम् वार्ता न कर्तव्या न श्रव्याश्च कदाचन
तत्पादचारस्थाने सुरजस्नानादिकक्रियाः देवता प्रतिमां हित्वा लेख्या काष्ठादिजापि वा नयोषित् प्रतिमा स्पृश्या न वीक्षा बुद्धिपूर्वकम् न स्त्री प्रतिकृति कार्या न स्पृश्यम् योषितम् शुकम् न वीक्षम् नैथुन परम् प्राणिमात्रम् च ते धिया न स्पृश्यो नैक्षणीयश्च नारी वेषधर पुमान् न कार्यम् स्त्री समुद्दिश्य भगवद्गुणकीर्तनम् ब्रह्मचर्यव्रतत्याग परम् वाक्यम् गुरोरपि तैर्न मान्यम् सदा स्थेयम् धीरैस्तुष्टैरमानिभिः स्वातिनैकट्य मायान्ति प्रसभम् वनिता त्वया निवारणीया साभाश्च तिरस्कृत्यापि वादृतम् प्राणापद्युपपन्नायाम् स्त्रीणाम् स्वेषाम् च वा क्वचिता तदा स्पृष्टापि तद्रक्षा कार्या सम्भाष्यताश्च वा तैलाभ्यङ्गो न कर्तव्यो न धार्यम् चायुधम् तथा वेषो न विकृतो धार्यो जेतव्यारसनाचकैः परिवेषणकर्त्री स्याद्यत्र स्त्रीविप्रवेश्मने न गम्यम् तत्र भिक्षार्थम् गन्तव्यमितरत्र तु अभ्यासो वेदशास्त्राणाम् कार्यश्च गुरुसेवनम् वर्ज्यस्त्रीणामि वस्त्रेण पुंसाम् सङ्गश्च तैः सदा चर्मवारिन वैपेयम् जात्याभिप्रेण केनचित् पलाण्डुलशुनाद्यम् च तेन भक्ष्यम् न सर्वथा स्नानम् सन्ध्याम् च गायत्री जपम् श्रीविष्णुपूजनम् अकृत्वा वैश्वदेयम् च कर्तव्यम् नैव भोजनम् साधवो यथ ते सर्वे नैष्टिकब्रह्मचारिवत स्त्रीस्त्रेण सङ्गादिवज्यम् जेतव्याश्चण्डरारयः शरणेन्द्रियाणि ज्ञेयानि रसनातु विशेषतः न द्रव्यसङ्ग्रहः कार्यः कारणीयो न केनचित् न्यासो रक्षो न कस्यापि धैर्यम् त्याज्यम् न कर्हिचित् न प्रवेशयितव्याजः स्वावासे स्त्री कदाचन निरसङ्घविना रात्रौ चलितव्यमनापदि एकाकि भिन्न गन्तव्यम् तथा न क्वापि विनापदम् अनर्ध्यम् चित्रितम् वासः कुसुम्भाद्यैश्च रञ्जितम् न धार्यम् च महावस्त्रम् प्राप्तमन्यच्छयापि तत् भिक्षाम् सभामिना नैव गन्तव्यम् गृहिणो गृहम् व्यर्थः कालो न नेतव्यो भक्तिम् भगवतो विना पुमानेव भवेद्यत्र पक्वान्न परिवेषणः ईक्षणादि भवेन्नैव यत्र स्त्रीणाम् च सर्वथा तत्र गृहि गृहे भोक्तुम् गन्तव्यम् साधुभिर्मम अन्यथा मानमर्थित्वा पाकः कायम् स्वयम् च तैः आर्षभो भरतः पूर्वम् दृढविप्रो यथा भुवि अवर्ततात्र परमहंसे वृत्त्यम् तथैव तैः वर्णिभिः साधुभिश्चैतै वर्जनीयम् प्रयत्नतः ताम्बूलस्य हि फेनस्य कमालादेश्च भक्षणम् संस्कारेषु न भोक्तव्यम् गर्भाधानमुखे श्रुतैः प्रेतश्राद्धेषु सर्वेषु श्राद्धे तद्वादशाहिके दिवाश्वापो न कर्तव्यो रोगाद्यापदमन्तरा ग्राम्यवार्ता न कार्या च न श्रद्धा बुद्धिपूर्वकम् स्वप्यम् न नैश्च खट्वायाम् विना रोगादिमापदम् निश्चद्मवर्तितव्यम् च साधूनामग्रतः सदा गालिदानम् ताडनम् च कृतम् कुमतिभिर्जनैः क्षन्तव्यमेव सर्वेषाम् चिन्तनीयम् हितम् च तैः दूतकर्म न कर्तव्यम् पैशनम् चारकर्म च देहे हन्ता च ममता घकार्याम् वदनादिषु इति संक्षेपतो धर्मा सर्वेषाम् लिखिता मया साम्प्रदायिकग्रन्थेभ्यो ज्ञेय येषाम् तु विस्तरः सच्छास्त्राणाम् समुद्धृत्य सर्वेषाम् सारमात्मना पत्रीयम् लिखितानृणामभीष्टफलदायिनी इमामेव ततो नित्यमनुसृत्य मम श्रितैः यतात्मभिर्वर्तितव्यम् न तु स्वैरम् कदाचन
वर्तिष्यन्ते य इत्थम् हि पुरुषायोषितस्तथा ते धर्मादिचतुर्वर्गः सिद्धिम् प्राप्स्यन्ति निश्चितम् नेत्थम् याचरिष्यन्ति ते त्वस्मत्सम्प्रदायतः बहिर्भूता इति ज्ञेयम् स्त्रीपुंसैः साम्प्रदायिकैः शिक्षापत्र्या प्रतिदिनम् पाठोष्यामदुपाश्रितैः कर्तव्यो नक्षरज्ञैस्तु श्रावणम् कार्यमादरात् वक्रभावे तु पूजैव कार्याश्चा प्रतिवासरम् मद्रूपमिति मद्वाणी मान्येयम् परमादरात् युक्ताय सम्पदा देव्या दातव्येयम् तु पत्रिका आसुर्या सम्पदाढ्याय पुंसे देयान कर्हिदित विक्रमार्कशकश्चाब्दे नेत्राश्चवसु भूमिते वसन्ताद्य दिने शिक्षा पत्रीयम् लिखिता शुभा द्विजाश्रितानाम् सरलार्तिहन्ता स धर्म भक्तेरवनम् विधाता दाता सुखानाम् मनसेप्सितानाम् तनोतु कृष्णाखिल मङ्गलम् नः।